साद्रशीरिका पुरुषः साद्राक्षः साद्रपादः शभोमेकं सर्वदशदशदशङ्कुलं मा पुरुषये भेदगुं सर्वं जलभूतं जठवाप्यं मा उदामरशेषानो जदन्नेनातिरोहते हितावानशमहिमादो जायांश पुरुषः पादोश विश्वाभूतानि त्रिपादशमृदन् दिवे त्रिपादोर्धवदे पुरुषः पादोषेह भवद्गुणः ततो विकङ्गक्रामशासनानशने अभिततो विराट जायत विराजो अधिपूरुषः सजातो भूमिमतो पुरः तस्माद् सर्वोत्तरिचः सामानिजगिरे चन्दागं सजगिरे अजायन्त जे केजो वयादतः गावो अजगिरे तस्मात् जाता अजावयः तं जगन्धैर्य प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अजयन्त साध्यारिकजजे जगदोः कथिदागरकल्पन्नामुखं किमशासेत् किं बाहो किमोरो पादा उचेते ब्राह्मणो समुखमासेद्बाहो राजन्यः कृतः ओरो सदजतवेश्यः शूद्रो जायता चन्द्रमा मनसो जातचक्षोः शूद्रो जायता आसीदन्तरिचकं शेषोद्योः समवर्तता पृथिव्यां भूमिदिशः श्रोत्रा तथा लोकान् कल्पयन्ना चतुर्गेणाविका देवा जगमतन्मता वसन्तौ सासेदार्जं ग्रेग्मर्वः सन्परितश्रीः सप्तसमितः कृताः देवा जगतन्माना अवदनं पुरुषं पशुं जजनेन जजमयजन्तदेवास्तानि धर्माणि प्रथमान्यासन्नः ते अनाकं महिमानः ससञ्जत पूर्वे साध्याः सन्ति देवा दश विश्वकर्मणः समवर्तताग्रे दशदशाविधधूपमेति तन्मृतसदेव त्वमाजानमग्रे भेदाहमेदं पुरुषं महान्तमादिजवर्णा तमसा परस्तादा तिमृतमेति नान्यः पन्था विदधेयनाया प्रजापति शरति गर्भे अन्तर्जायमानो बहुधा विजायते दशयोनिं परिपसन्ति धीरा तस्मिन् तत्सर्वभुवनानि विश्वा आदवतिजो देवानां पुरोहितः पूर्वोजो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदपुरन्नाजस्त्वेवं ब्राह्मणो विजात स देवा असन्वसे श्रेष्ठते लक्ष्मी पारसे नक्षत्राणि रूपमसिनो व्याप्तं मा इषं निगाणं मुम्मयिकाणं सर्वलोकं मयिकाणम्